श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। श्रीमद्भागवते प्रथमस्कन्धे चतुर्दशोऽध्यायः। सूत उवाच सम्प्रस्थिते द्वारकायां जिष्णौ बन्धुदिदृक्षया ज्ञातुं च पुण्यश्लोकस्य कृष्णस्य च विचेष्टितं। सूत उवाच सम्प्रस्थिते द्वारकायां जिष्णौ बन्धुदिदृक्षया ज्ञातुं च पुण्यश्लोकस्य कृष्णस्य च विचेष्टितं। व्यतीताः कतिचिन्मासाः तदा नायात् ततोऽर्जुनः ददर्श घोररूपाणि निमित्तानि कुरुद्वहः। कालस्य च गतिं रौद्रां विपर्यस्तर्तु धर्मिणः पापीयसीं नृणां वार्तां क्रोधलोभानृतात्मनां। जिह्मः प्रायं व्यवहृतं षाढ्यमिश्रं च सौहृदं पितृमातृसुहृद्भ्रातृदम्पतीनां च कल्कनं। निमित्तान्यत्यरिष्टानि काले त्वनुगते नृणां लोभाद्यधर्मप्रकृतिं दृष्ट्वोवाचानुजं नृपः। युधिष्ठिर उवाच सम्प्रेषितो द्वारकायां जिष्णुर्बन्धुदिदृक्षया ज्ञातुं च पुण्यश्लोकस्य कृष्णस्य च विचेष्टितं। गताः सप्ताधुना मासाः भीमसेन तवानुजः नायाति कस्य वा हेतोः नाहं वेदेदमञ्जसा। अपि देवर्षिणादिष्टः स कालोऽयम् उपस्थितः यदात्मनोऽङ्गमाक्रीडं भगवान् उत्सिसृक्षति। यस्मान्नः सम्पदो राज्यं दाराः प्राणाः कुलं प्रजाः आसन् सपत्नविजयो लोकाश्च यदनुग्रहात्। पश्योत्पातान्नरव्याघ्र दिव्यान् भौमान् सदैहिकान् दारुणान् शंसतो दूराद् भयं नो बुद्धिमोहनम्। ऊर्वक्षि बाहवो मह्यं स्फुरन्त्यङ्ग पुनः पुनः वेपथुश्चापि हृदये आरात् दास्यन्ति विप्रियं। शिवैषोद्यन्तमादित्यम् अभिरौत्यनलानना माम् अङ्गसारमेयोऽयम् अभिरेफत्यभिरुवते। शस्ताः कुर्वन्ति मां सव्यं दक्षिणं पशवो परे वाहांश्च पुरुषव्याघ्र लक्षये रुदतो मम। मृत्युदूतः कपोतोऽयम् उलूकः कम्पयन्मनः प्रत्युलूकश्च कुह्वानैः अनिद्रौ शून्यमिच्छतः। धूम्रादिशः परिधयः कम्पते भूः सहाद्रिभिः निर्घातश्च महान्तात साकं च स्तनयित्नुभिः। वायुर्वातिखरस्पर्शो रजसा विसृजन्तमः असृक् वर्षन्ति जलदा भीभत्समिव सर्वतः। सूर्यं हतप्रभं पश्य ग्रहमर्दं मिथो दिवि ससङ्कुलैर्भूतगणैः ज्वलिते इव रोदसी। नद्यो नदाश्च क्षुभिताः सरांसि च मनांसि च न ज्वलत्यग्निराज्येन। कालोऽयं किं विधास्यति न पिबन्ति स्तनं वत्साः न दुह्यन्ति च मातरः। रुदन्त्यश्रुमुखा गावः न हृष्यन्त्यऋषभाव्रजे दैवतानि रुदन्तीव स्विद्यन्ति ह्युच्छलन्ति च। इमे जनपदाः ग्रामाः पुरोद्यानाकराश्रमाः भ्रष्टश्रियो निरानन्दाः किमघं दर्शयन्ति नः। मन्य एतैर्महोत्पातैः
नूनं भगवतः पदैः अनन्यपुरुषश्रीभिः हीना भूर्हतसौभगा इति चिन्तयतस्तस्य दृष्टारिष्टेन चेतसा राज्ञः प्रत्यागमद्ब्रह्मन् यदुपुर्याः कपिध्वजः तं पादयोर्निपतितम् अयथा पूर्वम् आतुरम् अधोवदनम् अब्बिन्दून् सृजन्दं नयनाब्जयोः विलोक्योद्विग्नहृदयः विच्छायम् अनुजं नृपः पृच्छति स्म सुहृन्मध्ये संस्मरन् नारदेरितं युधिष्ठिर उवाच कच्चिदानर्थपुर्यां नः स्वजनाः सुखमासते मधुभोजदशार्हार्ह सात्वदान्धगवृष्णयः शूरो मातामहः कच्चित् स्वस्त्यास्ते वाथमारिषः मातुलः सानुजः कच्चित् कुशल्यानकदुन्दुभिः सप्तस्वसारस्तत्पत्न्यः मातुलान्यः सहात्मजाः आसते सस्नुषाः क्षेमं देवकी प्रमुखाः स्वयं कच्चिद्राजाहुको जीवति असत्पुत्रोऽस्य चानुजः हृदीकः ससुतो क्रूरः जयन्दगदसारणाः आसते कुशलं कच्चित् ये च शत्रुजिदादयः कच्चिदास्ते सुखं रामः भगवान् सात्वतां प्रभुः प्रद्युम्नः सर्ववृष्णीनां सुखमास्ते महारथः गम्भीररयो निरुद्धः वर्धते भगवानुत सुषेणश्चारुदेष्णश्च साम्बो जाम्बवती सुतः अन्ये च कार्ष्णिप्रवराः सपुत्रा ऋषभादयः तथैवानुचराः शौरेः श्रुतदेवोद्धवादयः सुनन्दनन्दशीर्षण्या ये चान्ये सात्वतर्षभाः अपि स्वस्त्यासते सर्वे रामकृष्णभुजाश्रयाः अपि स्मरन्ति कुशलम् अस्माकं बद्धसौहृदाः भगवानपि गोविन्दः ब्रह्मण्यो भक्तवत्सलः कच्चित् पुरे सुधर्मायां सुखमास्ते सुहृद्वृतः मङ्गलाय च लोकानां क्षेमाय च भवाय च आस्ते यदुकुलाम्भोधौ आद्यो आनन्दसखः पुमान् यद्बाहुदण्डगुप्तायां स्वपुर्यां यदवोर्चिताः क्रीडन्ति परमानन्दं महापौरुषिका इव यत्पादशुश्रूषणमुख्यकर्मणा सत्यादयो द्व्यष्टसहस्रयोषितः निर्जित्यसङ्ख्ये त्रिदशान्तदाशिषः हरन्ति वज्रायुधवल्लभोचिताः यद्बाहुदण्डाभ्युदयानुजीविनः यदुप्रवीरा ह्यकुतो भयामुहुः अतिक्रमन्त्यङ्घ्रिभिराहृतां बलात् सभां सुधर्मां सुरसत्तमोचितां कच्चित्ते अनामयं तात भ्रष्टतेजा विभासि मे अलब्धमानोऽवज्ञातः किं वा तात चिरोषितः कच्चिन्नाभिहतो भावैः शब्दादिभिरमङ्गलैः न दत्तमुक्तमर्थिभ्यः आशया यत्प्रतिश्रुतं कच्चित्त्वं ब्राह्मणं बालं गां वृद्धं रोगिणं स्त्रियं शरणोपसृतं सत्वं नात्याक्षीः शरणप्रदः कच्चित्त्वं नागमो गम्यां वा सत्कृतां स्त्रियं पराजितो वाथ भवान् नोत्तमैर्नासमैः पथि अपि स्वित्पर्यभुङ्क्तास्त्वं सम्भोज्यान् वृद्धबालकान् जुगुप्सितं कर्म किञ्चित् कृतवान्न यदक्षमं कच्चित् पृष्ठतमेनाथ हृदयेनात्मबन्धुना शून्योऽस्मि रहितो नित्यं
मन्यसे ते अन्यथा नरुक् कच्चित् प्रेष्ठतमेनाथ हृदयेनात्मबन्धुना शून्योऽस्मि रहितो नित्यं मन्यसे तेऽन्यथा नरुक् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे युधिष्ठिरवितर्को नाम चतुर्दशोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा।